ಶ್ರುತಿಸ್ಮೃತಿ ಪುರಾಣಾನಾಂ ಆಲಯಂ ಕರುಣಾಲಯಂ ನಮಾಮಿ ಭಗವತ್ಪಾದ ಶಂಕರಂ ಲೋಕಶಂಕರಂ. ಅಪಾರ ಕರುಣಾ ಸಿಂಧುಂ ಜ್ಞಾನದಂ ಶಾಂತರೂಪಿಣಂ ಶ್ರೀಚಂದ್ರಶೇಖರ ಗುರುಂ ಪ್ರಣಮಾಮಿ ಮುದಾನ್ವಹಂ. हरिः ओम्. समञ्जुमे समदानस्य कर्तास्माकेभिर्नृभिः सूर्यम् सनते अस्मिन्नः सत्पातिः पुरुहूतो मरुत्वान्नो भवत्विन्द्रा ऊती तमूतयोर्णगच्छूरासातौ ताम् क्षेमस्य क्षितजः कृण्व तत्र स विश्वस्य करुणस्येष एको मरुत्वान्नो भवत्विन्द्रा ऊती तमत्सन्तशवास उत्सवेषु नरो नरमवासेतन्धनाय सो अन्धे चित्तमासि ज्योतिर्विदन्मरुत्वान्नो भवत्विन्द्रा ऊती स सव्येनाजमतिद्राधातश्चित्स दक्षिणे सङ्गृभीता कृतानि स कीरिणा चित्सनीताधनानि मरुत्वान्नो भवत्विन्द्रा ऊती सग्रामेभिः सनीता सरसेभिर्विदे विश्वाभिः कृष्यभिर्न्वा अद्य सपोंस्येभिरभिभोर्षस्तेर्मरुत्वान्नो भवत्विन्द्रा ऊती. ॐ शान्तिः शान्तिः शान्तिः. हरिः ओम्.